मधुपकितव बन्धो मा स्पृशाङ्घ्रिं सपत्न्या कुचविलुलितमाला कुङ्कुमाश्मश्रुभिर्नः वहतु मधुपतिस्तान् मानिनीनां प्रसादं यदु सदसि विडम्ब्यं यस्य दूतस्त्वमीदृक् सकृदधर सुधां स्वां मोहिनीं पाययित्वा सुमनस इव सद्यो यस्य जेस्मान् भवादृक् परिचरति कथं तत्पादपद्मं नु पद्मा ह्यपिबत हृतचेत ह्युत्तमश्लोकजल्पैः किमिह बहुषढङ्ग्रे गायसि त्वं यदूनामधिपतिमग्रहाणामग्रतो नः पुराणं विजयसखसखीनां गीयतां तत्प्रसङ्गः क्षपितकुचरुजस्ते कल्पयन्तीष्टमिष्टाः दिवि भुवि चरसायां का स्त्रियास्तद्दुरापाः कपटरुचिरहास भ्रूविजृम्भस्य या स्युः चरणरज उपास्ते यस्य भूतिर्वयं का अपि च कृपणपक्षे ह्युत्तमश्लोकशब्दः विसृज शिरसि पादं वेद्म्यहं चाटुकारैरनुनय विधुषस्ते भ्येत्य दौत्यैर्मुकुन्दात् स्वकृत इह विसृष्टा पत्यपत्यन्यलोका व्यसृजदकृतचेताः किं नु सन्धेयमस्मिन् मृगयुरिव कपीन्द्रं विव्यधे लुब्धधर्मा स्त्रियमकृतविरूपां स्त्रीजितः कामयानां बलिमपि बलिमत्वा वेष्टयध्वांशवद्यस्तदलमसितसख्यैर्दुस्त्यजस्तत्कथार्थः यदनुचरितलीला कर्णपीयूषविप्रोट् सकृददनविधूता द्वन्द्वधर्मा विनष्टा सपदि गृहकुटुम्बं दीनमुत्सृज्य दीना बहव इह विहङ्गा भिक्षुचर्यां चरन्ति वयमृतमिव जिह्मा व्याहृतं श्रद्दधाना कुलिकरुतमिवाज्ञा कृष्णवध्वो हरिण्यः तदृशुरसकृदेतत् तन्नखस्पर्शतीव्रा स्मररुज उपमन्त्रिन् भण्यतामन्यवार्ता प्रियसख पुनरागाः प्रेयसा प्रेषितः किं वरय किमनुरुन्धे मानिनीयोऽसि मेङ्गा नयसि कथमिहास्मान् दुस्त्यजद्वन्द्वपार्श्वं सततमुरसि सौम्या श्रीर्वधूः साकमास्ते अपिबत मधुपुर्यामार्यपुत्रोऽधुनास्ते स्मरति स पितृगेहान् सौम्यबन्धूंश्च गोपान् क्वचिदपि स कथानः किङ्करीणां गृणीते भुजमगुरुसुगन्धं मूर्ध्न्यधास्यत् कदा नु